अथ 27 सर्गः। इत्युक्ता सीतया घोरम् राक्षस्यः क्रोधमूर्च्छिताः काश्चिज्जग्मुस्तदाख्यातुम् रावणस्य दुरात्मनः। ततः सीतामुपागम्य राक्षस्यो भीमदर्शनाः पुनः परुषमेकार्थमनर्थार्थमथाब्रुवन् अद्येदानीम् तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मांसमेतद्यथा सुखम्। सीताम् ताभिरनार्याभिर्दृष्ट्वा सन्तर्जिताम् तदा राक्षसी त्रिजटा वृद्धा प्रबुद्धा वाक्यमब्रवीत् आत्मानम् खादतानार्या न सीताम् भक्षयिष्यथ जनकस्य सुतामिष्टाम् स्नुषाम् दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः राक्षसानामभावाय भर्तुरस्याभवाय च एवमुक्तास्त्रिजटया राक्षस्यः क्रोधमूर्च्छिताः सर्वा एवाब्रुवन् भीतास्त्रिजटाम् तामिदम् वचः कथयस्व त्वया दृष्टः स्वप्नोऽयम् कीदृशो निशि तासाम् श्रुत्वा तु वचनम् राक्षसीनाम् मुखोद्गतम् उवाच वचनम् काले त्रिजटा स्वप्रसंश्रितम् गजदन्तमयीम् दिव्याम् शिबिकामन्तरिक्षगाम् युक्ताम् वाजिसहस्रेण स्वयमास्थाय राघवः शुक्लमाल्याम्बरधरो लक्ष्मणेन समागतः स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तम् श्वेतपर्वतमास्थिता रामेण सङ्गता सीता भास्करेण प्रभा यथा राघवश्च पुनर्दृष्टश्चतुर्दन्तम् महागजम् आरूढः शैलसङ्काशम् चकास सह लक्ष्मणः ततस्तु सूर्यसङ्काशौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीम् पर्युपस्थितौ ततस्तस्य नगस्याग्रे ह्याकाशस्थस्य दन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्धमाश्रिता भर्तुरङ्कात् समुत्पत्य ततः कमललोचना चन्द्रसूर्यौ मया दृष्टा पाणिभ्याम् परिमार्जति ततस्ताभ्याम् कुमाराभ्यामास्थितः स गजोत्तमः सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः पाण्डुरर्षभयुक्तेन रथेनाष्टयुजा स्वयम् इहोपयातः काकुत्स्थः सीतया सह भार्यया शुक्लमाल्याम्बरधरो लक्ष्मणेन सहागतः ततोऽन्यत्र मया दृष्टो रामः सत्यपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह वीर्यवान् आरुह्य पुष्पकम् दिव्यम् विमानम् सूर्यसन्निभम् उत्तराम् दिशमालोच्य प्रस्थितः पुरुषोत्तमः एवम् स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह भार्यया न हि रामो महातेजाः शक्यो जेतुम् सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गः पापजनैरिव रावणश्च मया दृष्टो मुण्डस्तैलसमुक्षितः रक्तवासाः पिबन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकादद्य रावणः पतितः क्षितौ कृष्यमाणस्त्रिया मुण्डो दृष्टः कृष्णाम्बरः पुनः रथेन खरयुक्तेन रक्तमाल्यानुलेपनः पिबंस्तैलम् हसन् नृत्यम् भ्रान्तचित्ताकुलेन्द्रियः गर्दभेन ययौ शीघ्रम् दक्षिणाम् दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्षिरा भूमौ गर्दभाद्भयमोहितः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्तरूपो दिग्वासा दुर्वाक्यम् प्रलपन् बहु दुर्गन्धम् दुःसहम् घोरम् तिमिरम् नरकोपमम् मलपङ्कम् प्रविश्याशु मग्नस्तत्र स रावणः
प्रस्थितो दक्षिणामाशाम् प्रविष्टो कर्दमम् ह्रदम् कण्ठे बद्ध्वा दशग्रीवम् प्रमदा रक्तवासिनी काली कर्दमलिप्ताङ्गी दिशम् याम् प्रकर्षति एवम् तत्र मया दृष्टः कुम्भकर्णो महाबलः रावणस्य सुताः सर्वे मुण्डास्तैलसमुक्षिताः वराहेण दशग्रीवः शिशुमारेण चेन्द्रजित् उष्ट्रेण कुम्भकर्णश्च प्रयातो दक्षिणाम् दिशम् एकस्तत्र मया दृष्टः श्वेतच्छत्रो विभीषणः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्खदुन्दुभिनिर्घोषैर्नृत्तगीतैरलङ्कृतः आरुह्य शैलसङ्काशम् मेघस्तनितनिस्वनम् चतुर्दन्तम् गजम् दिव्यमास्ते तत्र विभीषणः चतुर्भ्यः सचिवैः सार्धम् वैहायसमुपस्थितः समाजश्च महान् वृत्तो गीतवादित्रनिस्वनः पिबताम् रक्तमाल्यानाम् रक्षसाम् रक्तवाससाम् लङ्का चेयम् पुरी रम्या सवाजिरथकुञ्जरा सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिता दग्धा रामस्य दूतेन वानरेण तरस्विना पीत्वा तैलम् प्रमत्ताश्च प्रहसन्त्यो महास्वनाः लङ्कायाम् भस्मरूक्षायाम् सर्वा राक्षसयोषितः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः रक्तम् निवसनम् गृह्य प्रविष्टा गोमयह्रदम् अपगच्छत पश्यध्वम् सीतामाप्नोति राघवः घातयेत्परमामर्षि युष्मान् सार्धम् हि राक्षसैः प्रियाम् बहुमताम् भार्याम् वनवासमनुव्रताम् भर्त्सिताम् तर्जिताम् वापि नानुमंस्यति राघवः तदलम् क्रूरवाक्यैश्च सान्त्वमेवाभिधीयताम् अभियाचाम वैदेहीमेतद्धि मम रोचते यस्याह्येवम् विधः स्वप्नो दुःखितायाः प्रदृश्यते सा दुःखैर्बहुभिर्मुक्ता प्रियम् प्राप्नोत्यनुत्तमम् भर्त्सितामपि याचध्वम् राक्षस्यः किम् विवक्षया राघवाद्धिभयम् घोरम् राक्षसानामुपस्थितम् प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा अलमेषा परित्रातुम् राक्षसीर्महतो भयात् अपि चास्या विशालाक्ष्या न किञ्चिदुपलक्षये विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् छाया वैगुण्यमात्रम् तु शङ्के दुःखमुपस्थितम् अदुःखार्हामि माम् देवीम् वैहायसमुपस्थिताम् अर्थसिद्धिम् तु वैदेह्याः पश्याम्यहमुपस्थिताम् राक्षसेन्द्रविनाशम् च विजयम् राघवस्य च निमित्तभूतमेतत्तु श्रोतुमस्या महत्प्रियम् दृश्यते च स्फुरच्चक्षुः पद्मपत्रमिवायतम् ईषद्धि वास्या दक्षिणाया ह्यदक्षिणः अकस्मादेव वैदेह्या बाहुरेकः प्रकम्पते करेणुहस्तप्रतिमः सव्यश्चोरुरणुत्तमः वेपन् कथयतीवास्या राघवम् पुरतस्थितम् पक्षीदशाखानिलयः प्रविष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागताम् वाचमुदीरयाणः पुनः पुनश्चोदयतीव हृष्टः ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद्यदि तत्तथ्यम् भवेयम् शरणम् हि वः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 27 सर्गः।